प्रधानमंत्री नरेंद्र मोदी न्यगादीत् यत् आत्मनिर्भर भारतस्य प्रबलम् अस्मदीयं संकल्पबलं नास्ति आत्मकेन्द्रितं भारतम् इतोपि सक्षमस्वरूपे समानयितुं वैश्विकीं शान्तिम् अर्थव्यवस्थां च सुदृढां सुस्थिरामपि विधातुम् एतदेव बलं स्यात् सर्वथा सहायकम्। हिंद महासागरे तावत् सकल सुरक्षोपलब्धये भारतीय क्षमतापि विवर्धयिष्यते। रणनीति क्षेत्रमालक्ष्य सहयोगी मित्रदेशान् यावच्च रक्षापूर्ति प्रापकत्वमपि भारतेन भवेत् समर्जितं संकल्पबलमदः स्वीकृत्यैव। प्रधानमन्त्रिणा परिगणिताः रक्षा क्षेत्रे आत्मनिर्भरं भारतं निर्मातुम् उत्थापिताः पदक्रमाः। तेन प्रोक्तं यत् रक्षोपकरणानाम् आयातक्रमे प्रतिबन्धप्रवर्तनद्वारा गृहोद्योगक्षेत्रं स्यात् प्रवर्धमान प्रायं सकल सैन्य प्रमुखस्य नियुक्तिसन्निभैः निर्णयैरपि नवभारतीयात्मविश्वासपरः संकल्पः एव ख्याप्यमानः। चीन संबद्धं प्रकरणमाधृत्य विदेश मन्त्रालयेन ख्यापितं यत् सद्यः एव समाचरिते राजनैकवार्ताक्रमे पक्षद्वयमपि लम्बितविषयाणां यथाशीघ्रं समाधानाय जातं सहमतम्। देशद्वयस्य सैनिकाः साकल्येन वास्तविकसीमारेखा क्षेत्रतः पृष्ठीभूय यथा निर्धारितसैन्यस्थात्राणि यावत् भवन्तु। भारतीय रिजर्व बैंक इत्येतेन उच्चतम भारतीयाधिकोषस्वरूपेण कुसीदमितौ अतोपि अपचितेः प्रकटिता संभावना। एतदधिकोषाध्यक्षपदव्यासीनः शक्तिकान्तदासो न्यगदत् कामं कुसीदमितेषु भवेत् नैयून्यसमानयनं नीतिगतपदक्षेपान्तरानयनं वा न साम्प्रतं परं तुणीरतेराः अवशेषायमाणाः इति। कोरोना विरुद्धे जायमाने संघर्षे भूयोपि लक्ष्यते भारतीयं सुदृढस्वरूपं। स्वस्थीभूतानां संख्या समेध्य 25 लक्षतोप्यधिका, स्वस्थतामितिः प्रतिशतं 67 मृत्युप्रातिशत्यं द्विमानतो यद्यपि न्यूनायितं तथाप्येतत् एकं यावत् आनेतुं तात्पर्यम्। केन्द्रीय स्वास्थ्य सचिवेन नवसंख्याकैः राज्यैः एकेन केन्द्रशासितप्रदेशेन च सम्पृक्तानि कोरोना प्रकरणाधृतानि विहितानि मन्त्रणादीनि इति। अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतामत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेंद्र मोदी रक्षाक्षेत्रे आत्मनिर्भरं भारतम् इति विषयम् अवलम्ब्य आयोजितं कार्यक्रमं समबोधयत्। तेन निगदितं यत् सम्प्रति देशे स्थितिः परिवर्तते। विगतेषु कतिपयवर्षेषु भवद्भिः अनुभूतं स्यात् यत् अस्माभिः निरन्तरम् एतत् क्षेत्रसम्बद्धानां सर्वासामपि जटिलतानां विच्छेदप्रयासाः विधीयन्ते इति। अब स्थिति बदल रही है। पिछले कुछ वर्षों में आपने अनुभव किया होगा कि हमारा प्रयास इस सेक्टर से जुड़ी सभी बेड़ियां तोड़ने का एक निरंतर प्रयास है। हमारा उद्देश्य है कि भारतीय में मैन्युफैक्चरिंग बढ़े, नई टेक्नोलॉजीज का भारत में ही विकास हो और प्राइवेट सेक्टर का इस विशेष क्षेत्र में अधिकतम विस्तार हो। और इसके लिए लाइसेंसिंग प्रक्रिया में सुधार, लेवल प्लेइंग फील्ड की तैयारी, एक्सपोर्ट की प्रक्रिया का सरलीकरण, ऑफसेट के प्रावधानों में सुधार, ऐसे अनेक कदम उठाए गए हैं। प्रधानमंत्री नरेंद्र मोदी इतोतिरिक्तं व्याज्ञापयत् यत् प्रशासनेन उत्थापितैः पदक्रमैः रक्षाक्षेत्रविषये देशे नवैका मानसिकता सर्वैरपि अनुभूयमाना। तेनोक्तं यत् दीर्घकालं यावत् रक्षोत्पादने वैदेशिकनिवेशः नैवानुमतः आसीत्। मदीयप्रशासनकाले अत्र अतोपि परिष्काराः विहिताः। अत्र प्राथम्येन तावत् अस्मिन् क्षेत्रे प्रतिशतं 74% वैदेशिकनिवेशमार्गोऽस्ति प्रशस्तीभूतः। रक्षा क्षेत्र में देश में एक नई मानसिकता हम सब अनुभव कर रहे हैं। एक नई मानसिकता का जन्म हुआ है। आधुनिक और आत्मनिर्भर भारत के निर्माण के लिए रक्षा क्षेत्र में आत्मविश्वास की भावना अनिवार्य है। बहुत लंबे समय से देश में चीफ ऑफ डिफेंस स्टाफ की नियुक्ति पर विचार किया जा रहा था, लेकिन निर्णय नहीं हो पा रहा था। यह निर्णय नए भारत के आत्मविश्वास का प्रतीक है।
पहली बार इस सेक्टर में 74% तक एफडीआई ऑटोमेटिक रूट से आने का रास्ता खोला जा रहा है। प्रधानमंत्री एतदतिरिच्यापि अवोचत् यत् ईज ऑफ डूइंग बिजनेस अर्थात् सारल्येन वाणिज्यिक गतिविधिम् अधिकृत्य इदानीं यावत् विहितानां परिष्काराणां सुपरिणामाः विश्वेन सुष्ठुतया सन्ति अवलोकिताः। विदेश मन्त्रालयेन स्पष्टीकृतं यत् सीमक्षेत्रेषु विवादोन्मूलनं समीहते भारतम् इति। एतदर्थं भारत-चीन-देशयोः सेनाः निश्चयेन वास्तविकनियन्त्रणरेखायां नैज यथापूर्वस्थितिम् अनुपालयन्तु इति। विदेशविभागीयः प्रवक्ता अनुराग श्रीवास्तवो न्यगादीत् यत् उभयोर्देशयोः राजनयिकाः सैन्यस्तरे समाचरितेन संवादमाध्यमेन यथाशीघ्रं यथासम्भवं च समस्यासमाधानार्थं प्रयतन्ते। Week, the 18th meeting of the WMCC took place, and during the meeting the two sides had a candid and in-depth exchange of views on the existing situation in the border areas. Both sides have reaffirmed that two sides will continue to sincerely work towards complete disengagement of the troops along the LAC in the western sector, in accordance with the agreements reached between the two foreign ministers and the two special representatives during the conversation on the 5th of July. Both sides also agree that full restoration of peace and tranquility in the border areas would be essential for the overall development of bilateral relations. The two sides had also agreed to continue their engagements both through diplomatic and military channels. वस्तुसेवाकर संग्रहक्रमे राज्यानां हानिम् अल्पीकर्तुं ह्यः वस्तुसेवाकर परिषदः समुपवेशनमेकं सम्भूतं यत्र सिद्धान्तद्वयमाधृत्य सहमतिरभूत्। यदाधृत्य राज्यानि प्रति विशेषतः निर्देशाः प्रेषयिष्यन्ते ततश्च 7 दिनाभ्यन्तरे एव पुनरपि वस्तुसेवाकर परिषदः समुपवेशनं स्यात् समनुष्ठितम्। असमप्रदेशे ओडिशा प्रदेशे अनारतं भूयमानेन वृष्ट्याधिक्येन वैतरणी सुवर्णरेखा जलका महानदीनां जलस्तरे विशेषतो वृद्धिः समालक्ष्यमाणास्ति। तत्रत्यं जनजीवनं चानया अस्तव्यस्तप्राया इव। शस्यसङ्कुलमपि आधिक्येन तत्र क्षतिग्रस्तमभूत्। राष्ट्रियापत्प्रतीकारबलेन राज्ये तावत् साहाय्योद्धारकार्याणि सजवं विधीयन्ते। कोरोना विरुद्धे संघर्षक्रमे देशेनाप्यते दिनानुदिनं नवं साफल्यं। यत्र कीर्तिसमर्जनपरं कोरोना परीक्षणं जायमानं तत्रैव पुनः स्वास्थ्यमाप्तवतां समाकलनमपि प्रतिशतस्तरे परिवर्धमानमस्ति। सहैव मृत्युप्रातिशत्यमपि न्यूनायते इति सुखावहं तथ्यमेकं। तावत् विगत 24 होरासु प्रायः 7.9 अभूवन् परीक्षणानि। एवं सर्वम् आकलय्य उपचतुः कोटिसंख्याकानि अभूवन् कोरोना परीक्षणानि साम्प्रतं यावत् देशे। परीक्षणप्रयोगशालास्तावत् सम्प्रति समेध्य 50,500 संख्याकाः अभवन् इति तावत् तथ्यविशेषः एकः। केन्द्रस्तरीयेण सचिवेन ह्यः नवसंख्याकराज्यानां केन्द्रशासितप्रदेशानां च मुख्यसचिवैः स्वास्थ्यसचिवैः सह विहितं दृश्यश्रव्यतन्त्रीयसमुपवेशनमेकं। तेन सर्वेपि विनिर्दिष्टाः यत् ते कोविड-19 इत्येतत् सम्बद्धं प्रबन्धनं नीत्यनुगुणं समीक्षणं च यथावसरं विदध्युः। यत्र मृत्युप्रातिशत्यम् एकतोऽपि न्यूनं विधातुं सर्वैरपि प्रयत्नम्। अवधेयास्पदं तथ्यमिदं यत् केन्द्रीयस्वास्थ्यसचिवः महाराष्ट्र पश्चिम बंगाल तमिलनाडु कर्नाटक तेलंगाना गुजरातोत्तरप्रदेश पंजाबान्ध्रप्रदेश जम्मू कश्मीर सम्बद्धैः स्वास्थ्य सचिवैः सह विहितवान् समग्रामपि वार्ताम्। संयुक्त राज्यामेरिकायां लौरा इत्याख्यचक्रवातकारणात् लुइसियाना टेक्सास् राज्ययोः विशेषतः दुष्प्रभावः आलक्ष्यमाणः। अधिगतसूचनानुसारं 4 जनाः एतेन मृताः। प्रबलजलौघकारणात् च तत्र भवनान्यपि क्षतिग्रस्तानि इव अजायन्त। चक्रवातेनानेन 5,00,000तोऽप्यधिकगृहेषु विद्युत् सौविध्यमपि प्रबाधितम्। प्रतिहोरं प्रायः 200 वेगयुतोऽयं चक्रवातः तत्रत्यानि तटीयक्षेत्राणि विशेषतः विहितवान् दुष्प्रभावितानि।
कोरोनाकालिकं सङ्कटम् अनुभूयमानम् अर्थव्यवस्था जगत् यथा सौविध्यम् अग्रे भवेत् प्रवर्धितं तदर्थं भारतीय रिजर्व बैंक इत्येतेन उच्चतम भारतीयाधिकोषस्वरूपेण पदक्षेपान्तराणि विधातुं शक्यन्ते। एतत् सङ्केतसमवाप्तिः संस्थायाः अस्याः नियन्त्रकद्वारा लब्धप्राया। तदनुसारं साधारणजनहितार्थं विनिर्णयाः यथाशीघ्रं ख्यापयिष्यन्ते, यत्र ऋणप्रदानाद्यधिकोषीयं कृत्यमपि यथा जनसौविध्यमेव भवेत् इत्यपि समाकल्यते। रक्षामन्त्री राजनाथ सिंहः गतदिने एनसीसी इत्यस्य चरिष्णुतन्त्रानुप्रयोगं समारभत। अमुना कोरोनाकाले विहितम् उक्तसंस्थायाः कार्यजातं भृशम् अनुशंसितम्। तेन प्रोक्तं यत् महामारी प्रसारावधौ प्रायः लक्षसङ्ख्याकः एनसीसी समूहः राष्ट्रसेवायां लग्नः अवर्तत। रक्षामन्त्री राजनाथ सिंहः सविशेषम् इदम् अब्रवीत् यत् कोरोनाकाले सेवाकार्येषु व्यापृतिवशात् एनसीसी इत्येतत् सम्बद्धैः प्रशिक्षुभिः निजपाठ्यक्रमाः नैव प्रपूरिताः। एतेन अनुप्रयोगारम्भेण तावत् ते सारल्येन पाठ्यक्रमं प्रपूरयिष्यन्ति इति। ऐप बहुत ही इंफॉर्मेटिव है। बहुत सारी इससे जानकारियां हमारे कैडेट्स को प्राप्त होंगी। तो इस ऐप की लॉन्चिंग के लिए, इस ऐप को बनाने में जो भूमिका रही है, उसके लिए मैं डीजी एनसीसी और उनकी पूरी टीम और इसके साथ साथ मैं सभी कैडेट्स को भी अपनी तरफ से हार्दिक बधाई देता हूं। एतत् वार्तासंस्करणं सम्पद्यते अधुना। अभिनववार्ताः पुनरादाय समुपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।